दशकं 42 शकटासुरवधम्। कदाभिजन्मर्क्षदिने तव प्रभो निमन्त्रितज्ञादिवधूमहीसुराः महानसस्त्वां सविधे निधाय सा महानसाधौ ववृते व्रजेश्वरीं ततो भवत्राणनियुक्तबालक प्रभीतिः सङ्क्रन्दनसङ्कुलारवैः विमिश्रमश्राविभवत्समीपतः परिस्फुटद्दारुचडच्चडारवः ततस्तदा कर्णसम्भ्रमश्राम प्रगम्भी वक्षोजभराव्रजाङ्गनाः भवन्तमन्तर्ददृशुः समन्ददः विनिस्पदद्दारुणदारुमध्यगम् शिशोरको किमभूदिति द्रुदम् प्रधाव्यनन्दः पशुपाश्च भूसुराः भवन्तमालोक्य यशोदया धृतम् समाश्वसन्नश्रुजदार्द्रलोचनाः कस्कोतु कौतुकस्तुत एष विस्मयो विसङ्गडं यच्च कडं विपाडितं न कारणं किञ्चिदिहेति ते स्थिताः स्वनासिका दत्तकरास्त्वदीक्षकाः कुमारकस्यास्य वयोधरार्थिनः प्ररोदने लोलपदाम्बुजाहतं मया दृष्टमनो विपर्यगात् इति च ते बालगा जगुः भिया तदा किञ्चिदजानदामेदम् कुमारकाणामतिदुर्घटं वचः भवत्प्रभावा विदुरैरितीरितं मनागिवा शङ्क्यद दृष्टपूदनैः प्रवालताम्रं किमिदं पदं शदं सरोजरम्यौनुकरौ विरोचितौ इति प्रसर्पत्करुणातरङ्गिताः त्वदङ्गमापस्पृशुरङ्गनाजनाः अये सुदं देहि जगत्पदे कृपा तरङ्गपादात् परिपादमध्यमे इति स्म सङ्गृह्य पिता त्वदङ्गकं मुहुर्मुहुः जातकण्टकः अनोनिलीनगिलकन्दुमागतः सुरारिरेवं भवदा विहिंसितः रजोऽपि नो दृष्टम् अमुष्य तत्कथं सधु शुद्धसत्त्वे त्वयि लीनवान् ध्रुवम् प्रपूजितैस्तत्र ततो द्विजादिभिः विशेषदोलम्बितमङ्गलाशिषः व्रजन् निजैर्बाल्यरसैर्विमोहयन् मरुत्पुराधीशरुजाञ्जहीहि मे सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरु भगवन् नमस्ते।